हरि ओं श्रीगुरुभ्यो नमः। श्री सीतालक्ष्मणभरतशत्रुघ्नहनुमत्समेत श्रीरामचन्द्रस्वामिने नमः। श्रीमद् वाल्मीकिरामायणं सुन्दरकाण्डम् एकपञ्चाशः सर्गः। हनुमदुपदेशः। तं समीक्ष्य महासत्वं सत्त्ववान् हरिसत्तमः वाक्यमर्थदव्यग्रस्ता उवाच दशाननम् अहं सुग्रीवसन्देशात् इह प्राप्तस्तवालयम् राक्षसेन्द्रा हरीशस्त्वां भ्राता कुशलमब्रवीत् भ्रातो शृणु समादेशं सुग्रीवस्य महात्मनः धर्मार्थोपहितं वाक्यम् इह सामुत्र क्षमं राजा दशरथो नाम रथकुञ्जरवाजिमान् पिदेव बन्धुर्लोकस्य सुरेश्वरसमुद्दितिः ज्येष्ठस्तस्य महाबाहो पुत्रा प्रियकरप्रभुः पितुर्निर्देशानिष्क्रान्तः प्रविष्टो दण्डकावनं लक्ष्मणेन सह भ्राता सीतया चाभिभार्यया रामो नाम महातेज धर्म्यं पन्थानमाश्रितः तस्य भार्या वने नष्टा सीता पतिमनुव्रता वैदेहस्य सुदारज्ञो जनकस्य महात्मनः स मार्गमाणस्तां देवीं राजपुत्रा सहानुजः ऋष्यमूकमनुप्राप्तः सुग्रीवेण समागतः तस्य तेन प्रतिज्ञातं सीताया परिमार्गणं सुग्रीवस्याभिरामेण हरिराज्यं निवेदितं ततस्तेन मृधे हत्वा राजपुत्रेण वालिनं सुग्रीवा स्थापितो राज्ये हरिर्यक्षाणां गणेश्वरः त्वया विज्ञातपूर्वश्च वाली वानरपुङ्गवः रामेण निहतः सङ्ख्ये शरेणैकेन वानरः स सीतामार्गणे व्यग्रः सुग्रीवा सत्यसङ्गरः हरीन् सम्प्रेक्षयामास दिशः सर्वा हरीश्वरः तां हरीणां सहस्राणि शतानि नियुतानि च दिक्षु सर्वासु मार्गन्धे हृदस्थोपरि चाम्बरे वैनदेयः समा केचित्तत्रानिलोपमाः असङ्गगदयः शीघ्रा हरिवीरा महाबलाः अहं तु हनुमान् नाम मारुतस्याौरससुतः सीतयास्तु कृते तूर्णं शतयोजनमायतं समुद्रं लङ्घयित्वैव तां दिदृक्षुरिहागतः भ्रमदा च मया दृष्ट्वा गृहेते जनकात्मजा तद्भवान् दृष्टधर्मार्थः तव कृतपरिग्रह परदारान्महाप्रज्ञा नोपरोधुं त्वमर्हसि न हि धर्मविरुद्धेषु बहुपायेषु कर्मसु मूलघादिषु सज्जन्ते बुद्धिमन्दो भवद्विधाः कश्च लक्ष्मणमुक्तानां रामगोपानुवर्तिनां शरणामग्रदस्तानं शक्तो देवासुरेष्वपि न चापि त्रिषु लोकेषु राजन् विद्येत कश्चन राघवस्य वेळीगम्य कृत्वा सुखमवाप्नुयात् तत्त्रिकालहितं वाक्यं धर्म्यमर्थानुबन्धि च मन्यस्व नरदेवाय जानकी प्रतिदीयतां दृष्ट्वा गियं मया देवी लब्धं यदिह दुर्लभम् उत्तरं कर्म यच्छेषं निमित्तं तत्र राघवः लक्ष्मीदेयं मया सीता तथा शोकपरायणा गृहेयां नाभिजानासि पञ्चास्यामिव पन्नगीं नेयं जरयितुं शक्या सासुरैरमरैरपि विषसंसृष्टमत्यर्थं भुक्तमन्नमिवौजसा तपः सन्तापलब्धस्ते योऽयं धर्मपरिग्रहः न सन्नाशयितुं न्यायम्
आत्मप्राणपरिग्रहः अवध्यतां तपो वीर्यात् भवान् समनुपश्यति आत्मानः सासुरैर्देवैर्हेतुस्त्राप्ययं महान् सुग्रीवो न हि देवोऽयं नासुरो न च राक्षसः न दानवो न गन्धर्वो न यक्षो न च पन्नगः हरीश्वरो हि सुग्रीवो राघवासतु मानुषः तस्मात् प्राणपरित्राणां कथं राजन् करिष्यसि न तु धर्मोपसंहारम् अधर्मफलसंहितं तदेव फलमन्वेति धर्मश्चाधर्मनाशनः प्राप्तं धर्मफलं तावत् भवता नात्र संशयः फलमस्याप्यधर्मस्य क्षिप्रमेव प्रपश्यसे जनस्थानवधं बुद्ध्वा बुद्ध्वा वालिवधं तदा रामसुग्रीवसख्यं च बुद्ध्यस्वाहितमात्मनः कामं कल्लहमप्येकः समाजिरथकुञ्जरां लङ्कां नाशयितुं शक्तः तस्यैष दुर्निश्चयः रामेण हि प्रतिज्ञातं हर्युच्च गणसन्निधौ उत्सादनममित्राणां सीता यैस्तु प्रदर्शिता अपकुर्वन् हि रामस्य साक्षादपि पुरन्दरः न सुखं प्राप्नुयादन्यः किं पुनस्त्वद्विधो जनः यां सीतेत्यभिजानासि येयं तिष्ठति ते वशे कालरात्रीति तां विद्धि सर्वलङ्काविनाशिनीं तदलं कालपाशेन सीता विग्रहरूपिणा स्वयं स्कन्धावसक्तेन क्षममात्मनि चिन्त्यतां सीतयास्तेजसा दग्धां रामकोपप्रपीडितां दह्यमानामिमां पश्य पुरीं साट्टप्रदोळिकां स्वानिमित्राणि मन्त्रींश्च ज्ञातीन् भ्रातॄन् सुतान् हितान् भोगान् दारांश्च लङ्काच मा विनाशमुपानयः सत्यं राक्षसराजेन्द्र शृणुष्व वचनं मम रामदासस्य दूतस्य वानरस्य विशेषतः सर्वान् लोकान् सुसंहृत्य सभूतान् सचराचरान् पुनरेव तथा सृष्टुं शक्तो रामो महायशाः देवासुरनरेन्द्रेषु यक्षरक्षो गणेषु च विद्याधरेषु सर्वेषु गन्धर्वेषु रगेषु च सिद्धेषु किन्नरेन्द्रेषु पदत्रिषु च सर्वतः सर्वभूतेषु सर्वत्र सर्वलोकेषु नास्ति सः यो रामं प्रतियुध्येत विष्णुतुल्यपराक्रमं सर्वलोकेश्वरस्येह कृत्वा विप्रियमीदृशं रामस्य राजसिंहस्य दुर्लभं तव जीवितं देवाश्च दैत्याश्च निशाचरेन्द्र गन्धर्वविद्याधरनागयच्छाः रामस्य लोकत्रयनायकस्य साधुं न शक्ता समरेषु सर्वे ब्रह्मा स्वयंभूस्तदुराननो वा रुद्रस्त्रिनेत्रस्त्री पुरान्तको वा इन्द्रो महेन्द्रसुरनायको वा त्रातुं न शक्ता युधि रामवध्यम् स सौष्ठवो वेदमधीनवादिनः कविर्निशम्या प्रतिमो प्रियं वचः दशानना कोपविवृत्तलोचना समादिशक्तस्य वधं महाकवेः इति श्रीमद् रामायणे सुन्दरकाण्डे एकपञ्चाशः सर्गः हरे राम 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 हरे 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 कृष्ण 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 हरे हरे सर्वं श्रीकृष्णार्पणमस्तु।